चंद्रमल्लगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नी राज्यलक्ष्मीनाम्नीं कुमारस्य वेङ्कटनरेशनामधेयस्य नित्युषानाम्नीं चिरञ्जीविनः निशवसायिनायुडनामधेयस्य सह कुटुम्बानाम्न्यात्मिकब्रह्मर्षिगोत्रोद्भवस्य वेङ्कटसत्यवरप्रसादरावनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्नीं कुमारस्य भोगलिङ्गाचार्यनामधेयस्य धर्मपत्नी देवीलक्ष्मीनाम्नीं चिरञ्जीविनः नागसायि सहस्रानाम्नीं नागसा लक्ष्मीनागऋतिकानाम्नीं सह कुटुम्बानां लोकेशमनु ब्रह्मर्षिगोत्रोद्भवस्य वेङ्कटसूर्यनागेश्वररावनामधेयस्य धर्मपत्नी अनुषानाम्नीं चिरञ्जीविनः वर्षितानाम्नीं चित्रश्रीनाम्नीं सह कुटुम्बानां काण्डवब्रह्मर्षिगोत्रोद्भवस्य विजयभास्करनामधेयस्य धर्मपत्नी जानकीनाम्नीं कुमारस्य सह कुटुम्बानां काण्डवब्रह्मर्षिगोत्रोद्भवस्य रामबाबुनामधेयस्य धर्मपत्नी कृष्णवेणीनाम्नीं सह कुटुम्बानां वसुनीलगोत्रोद्भवस्य ईश्वरकुमारनामधेयस्य धर्मपत्नी वर्षानाम्नीं चिरञ्जीविनः ऋषान् कृष्णनामधेयस्य सह कुटुम्बानां काण्डवब्रह्मर्षिगोत्रोद्भवस्य रामब्रह्मनामधेयस्य धर्मपत्नी मल्लेश्वरीनाम्नीं कुमारस्य अनन्तनागराजुनामधेयस्य धर्मपत्नी स्रवन्तीनाम्नीं चिरञ्जीविनः विराट्सूर्यनामधेयस्य सह कुटुम्बानां पविडिशुक्लगोत्रोद्भवस्य साकेत रामचौधरीनामधेयस्य धर्मपत्नी पूजानाम्नीं मितमानस्य लक्ष्मीदुर्गास्लाब्सण्टैल्स् समस्तव्यापाराभिवृद्धिसिद्ध्यर्थं रेचर्लगोत्रोद्भवस्य अजयप्रसादनामधेयस्य धर्मपत्नी नागाञ्जलिचन्द्रानाम्नीं चिरञ्जीविनः राजेश्वरीनाम्नीं पस्पन्तनामधेयस्य सह कुटुम्बानां विस्मयी ब्रह्मर्षिगोत्रोद्भवस्य वरलक्ष्मीनाम्नीं कुमारस्य मल्लेश्वररावनामधेयस्य धर्मपत्नी हेमावतीनाम्नीं चिरञ्जीविनः यशस्विनीनाम्नीं मनस्विनीनाम्नीं सह कुटुम्बानां हरिदशगोत्रोद्भवस्य राममूर्तिनामधेयस्य धर्मपत्नी महालक्ष्मीनाम्नीं कुमारस्य वेङ्कटनागनरसिंहमूर्तिनामधेयस्य धर्मपत्नी वेङ्कटपद्मावतीनाम्नीं सन्तानाभिवृद्धिसिद्धिद्वारा वंशाभिवृद्धिसिद्ध्यर्थं न्यात्मिकब्रह्मर्षिगोत्रोद्भवस्य श्रीनिवाससतीशकुमारनामधेयस्य धर्मपत्नी ब्रह्मरज्योतिनाम्नीं चिरञ्जीविनः ईशा सर्वाणीनाम्नीं लोहितदत्तात्रेयनामधेयस्य सह कुटुम्बानां पविडिपालगोत्रोद्भवस्य येडुकोलनामधेयस्य धर्मपत्नी जयलक्ष्मीनाम्नीं कुमारस्य विजयगोपालकृष्णनामधेयस्य धर्मपत्नी भार्गवीनाम्नीं चिरञ्जीविनः तीक्षणानाम्नीं सह कुटुम्बानां सिकनोरगोत्रोद्भवस्य वीरकुमारनामधेयस्य धर्मपत्नी कन्याकुमारीनाम्नीं कुमारस्य यस्मन्तनामधेयस्य वेदैश्वर्यनाम्नीं चिरञ्जीविनः वर्षितनामधेयस्य सह कुटुम्बानां विस्वग्नब्रह्मर्षिगोत्रोद्भवस्य सत्तयनामधेयस्य धर्मपत्नी सुशीलानाम्नीं चिरञ्जीविनः राघवाचार्यनामधेयस्य धर्मपत्नी श्रीजानाम्नीं शीघ्रमेव उन्नत आरोग्ययोग्यताप्रसिद्ध्यर्थं चिरञ्जीविनः रेणुश्रीनाम्नीं विद्याभिवृद्धिसिद्ध्यर्थं जगदीश्वराचार्यनामधेयस्य विद्यायोग्यतासिद्ध्यर्थं पूर्णलिङ्गालगोत्रोद्भवस्य शिवसुब्रह्मण्यं नामधेयस्य धर्मपत्नी बसवपुन्नम्मानाम्नीं कुमारस्य नागेन्द्रबाबुनामधेयस्य धर्मपत्नी कीर्तिनाम्नीं चिरञ्जीविनः गणश्विक्नामधेयस्य हिमश्रीनाम्नीं सह कुटुम्बानां इक्ष्वाकुलगोत्रोद्भवस्य साईश्रीरुद्वेतनामधेयस्य बुद्धिकुशलतासिद्धिद्वारा विद्यायोगितासिद्ध्यर्थं जनकुलगोत्रोद्भवस्य राजेशकुमारनामधेयस्य धर्मपत्नी साईश्रीनाम्नीं चिरञ्जीविनः लास्यश्रीफणिनामधेयस्य आद्यश्रीफणिनामधेयस्य सोहितरामकृष्णनामधेयस्य नागेश्वररावनामधेयस्य धर्मपत्नी श्रीलक्ष्मीनाम्नीं कुमारस्य शिवशङ्करनामधेयस्य धर्मपत्नी हेमलतानाम्नीं चिरञ्जीविनः वेदांशनामधेयस्य सह कुटुम्बानां पुलिगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी पद्मावतीनाम्नीं कुमारस्य दुर्गाप्रसादनामधेयस्य धर्मपत्नी हारिकानाम्नीं चिरञ्जीविनः ऋत्विक्नामधेयस्य सह कुटुम्बानां पुलिगोत्रोद्भवस्य किरणकुमारनामधेयस्य धर्मपत्नी काव्यानाम्नीं चिरञ्जीविनः साई शिवांशनामधेयस्य सह कुटुम्बानां जनकनोलगोत्रोद्भवस्य गोपालकृष्ण इलेक्ट्रिकल्स् अण्ड् ऐरन् हार्ड्वेर् समस्तव्यापाराभिवृद्धिसिद्ध्यर्थं सौरसेन ब्रह्मर्षिगोत्रोद्भवस्य मानेपल्ली लक्ष्मीकुमारीनाम्नीं कुमारस्य नागराजनामधेयस्य धर्मपत्नी तेजपार्वतीनाम्नीं चिरञ्जीविनः नाग अरुणाशरण्यानाम्नीं साहितीनाम्नीं नागसुब्रह्मण्यं नामधेयस्य धर्मपत्नी अमरेश्वरीनाम्नीं डून् चिरञ्जीविनः डूण्डी शङ्करनामधेयस्य परशुराममूर्तिनामधेयस्य सह कुटुम्बानां माडुपडिगोत्रोद्भवस्य साम्बयनामधेयस्य धर्मपत्नी कृष्णवेणीनाम्नीं चिरञ्जीविनः कनकदुर्गारावनामधेयस्य धर्मपत्नी कनकदुर्गानाम्नीं चिरञ्जीविनः वेङ्कटगणेशनामधेयस्य लक्ष्मीरेवतीनाम्नीं मोहनमारुतिसायिनामधेयस्य सह कुटुम्बानां विशल्यगोत्रोद्भवस्य निडुप्रोदः सुब्बारावनामधेयस्य धर्मपत्नी नागमणीनाम्नीं कुमारस्य आञ्जनेयप्रसादनामधेयस्य धर्मपत्नी वेङ्कटलक्ष्मीनाम्नीं चिरञ्जीविनः रोहितवैदेहीनामधेयस्य हर्षिताशस्वीनाम्नीं सह कुटुम्बानां काटेपल्लिगोत्रोद्भवस्य मदन्नामधेयस्य धर्मपत्नी मञ्जुलानाम्नीं चिरञ्जीविनः सुकृतनामधेयस्य कुशलानाम्नीं सह कुटुम्बानां पिङ्गलसुगोत्रोद्भवस्य प्रभाकररावनामधेयस्य कुमारस्य श्रीरघुरामनामधेयस्य धर्मपत्नी शारदानाम्नीं चिरञ्जीविनः पद्मजगदीशकुमारनामधेयस्य तेजश्री महालक्ष्मीनाम्नीं सह कुटुम्बानां प्रज्ञशब्रह्मर्षिगोत्रोद्भवस्य वीरराजनामधेयस्य धर्मपत्नी अंजली वरकुमारीनाम्नीं चिरञ्जीविनः भार्गवकुमारनामधेयस्य सह कुटुम्बानां सजमान्यजमान्यस्य
प्रत्नश ब्रह्मर्षिगोत्रोद्भवस्य साईबाबानामधेयस्य धर्मपत्नी दुर्गामलेश्वरीनाम्नीं चिरञ्जीविनः लास्य श्रीनाम्नीं यश्वितश्रीनाम्नीं मातृकानां सत्यवतीनाम्नीं सह कुटुम्बानां गालवब्रह्मामहामहर्षिगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नी विजयकुमारीनाम्नीं कुमारस्य वेङ्कटरवीकुमारनामधेयस्य धर्मपत्नी माधवीलतानाम्नीं चिरञ्जीविनः वेङ्कट असुतोषनामधेयस्य लास्यानाम्नीं वेङ्कटायान्नामधेयस्य सह कुटुम्बानां कौण्यगोत्रोद्भवस्य राजगोपालरावनामधेयस्य धर्मपत्नी शिवमहालक्ष्मीनाम्नीं कुमारस्य प्रभाकररावनामधेयस्य धर्मपत्नी सुरेखानाम्नीं चिरञ्जीविनः ललितमणिकण्ठनामधेयस्य मणिकर्णिकानाम्नीं सह कुटुम्बानां नागुलगोत्रोद्भवस्य दुर्गाप्रसादरावनामधेयस्य धर्मपत्नी सायन्मुषानाम्नीं चिरञ्जीविनः हेतानाम्नीं दक्षिणामधेयस्य सह कुटुम्बानां यज्ञपालब्रह्मर्षिगोत्रोद्भवस्य चिन्नाचार्यनामधेयस्य धर्मपत्नी अमरावतीनाम्नीं कुमारस्य अनन्तकृष्णनामधेयस्य उन्नता उद्योगयोग्यता सिद्ध्यर्थं धर्मपत्नी चैतन्यानाम्नीं चिरञ्जीविनः भवज्ञानाम्नीं सह कुटुम्बानां श्रीरङ्गभट्लगोत्रोद्भवस्य वेङ्कटसन्दीपनामधेयस्य धर्मपत्नी भार्गवीनाम्नीं चिरञ्जीविनः साई जिष्पक्नामधेयस्य जाह्नवी श्रीप्रभानाम्नीं शीघ्रमेव उन्नत आरोग्ययोग्यता सिद्ध्यर्थं यजमान्यस्य तेजोधर्मब्रह्मर्षिगोत्रोद्भवस्य सन्तोषाधारिणामधेयस्य धर्मपत्नी रेवतीनाम्नीं चिरञ्जीविनः श्रीष्नन्दन्नामधेयस्य ठाकुरनन्दन्नामधेयस्य मातृकानां सरोजिनीनाम्नीं सह कुटुम्बानां नागलगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नी पार्वतीनाम्नीं शीघ्रमेव उन्नत आरोग्ययोग्यता सिद्ध्यर्थं गोकुलकुमारनामधेयस्य धर्मपत्नी करुणरूपानाम्नीं उन्नत उद्योगयोग्यता सिद्ध्यर्थं चिरञ्जीविनः साई सत्यषण्मुखनामधेयस्य तशन् आर्यानामधेयस्य विद्या आरोग्ययोग्यता सिद्ध्यर्थं दाचनालगोत्रोद्भवस्य जगदीश्वररावनामधेयस्य धर्मपत्नी नागज्योतीनाम्नीं चिरञ्जीविनः कुन्दनश्रीनाम्नीं डमरकेश्वरीनाम्नीं सह कुटुम्बानां पविडपालगोत्रोद्भवस्य वेङ्कटशिवय्यनामधेयस्य धर्मपत्नी कनकदुर्गानाम्नीं कुमारस्य तन्वीकृष्णनागसागिनामधेयस्य सह कुटुम्बानां मार्कण्डेयगोत्रोद्भवस्य नागमल्लेश्वररावनामधेयस्य व्यापाराभिवृद्धिसिद्ध्यर्थं धर्मपत्नी श्रीलक्ष्मीनाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं मातृकानां पद्मकुमारीनाम्नीं सह कुटुम्बानां दीर्घायुष्ययोग्यता सिद्ध्यर्थं पविडपालगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी चूडामणीनाम्नीं कुमारस्य कुचलकुमारनामधेयस्य चिरञ्जीविनः विनय सुरेशकुमारनामधेयस्य आदिलक्ष्मीनाम्नीं चिरञ्जीविनः मनस्वीनाम्नीं जश्वितश्रीनाम्नीं सह कुटुम्बानां सजमान्यजमान्यस्य इक्ष्वाकुलगोत्रोद्भवस्य बालकोटेश्वररावनामधेयस्य धर्मपत्नी नागवेङ्कटबसवकुमारीनाम्नीं कुमारस्य रङ्गारावनामधेयस्य धर्मपत्नी सुकन्यानाम्नीं सायिधीरजनामधेयस्य सायिमुक्षितानाम्नीं वेङ्कटरमणानामधेयस्य नव्यदुर्गानाम्नीं साई श्रीरुद्वेदनामधेयस्य सह कुटुम्बानां अतः पिल्लपल्लगोत्रोद्भवस्य बालगङ्गाधरनामधेयस्य धर्मपत्नी पल्लवीनाम्नीं कुमारस्य पवनकुमारनामधेयस्य वंशीकृष्णनामधेयस्य सह कुटुम्बानां मानुषमयी ब्रह्मर्षिगोत्रोद्भवस्य दुर्गा श्रीनिवासनामधेयस्य पावनीश्वरीनाम्नीं जाह्नवीनाम्नीं सृजन्नामधेयस्य सह कुटुम्बानां यजमानस्य पितृवरः शङ्करन्नामधेयस्य सह कुटुम्बानां कश्यपब्रह्मर्षिगोत्रोद्भवस्य महेश्वराचार्यनामधेयस्य धर्मपत्नी अन्नपूर्णानाम्नीं कुमारस्य मणिकण्ठनामधेयस्य शीघ्रमेव पाणिग्रहणयोग्यता सिद्ध्यर्थं सनातनब्रह्मर्षिगोत्रोद्भवस्य रामादेवीनाम्नीं कुमारस्य दुर्गा राजेशनामधेयस्य धर्मपत्नी रानीनाम्नीं चिरञ्जीविनः तनीशनामधेयस्य दुर्गामहेशनामधेयस्य गीताञ्जलीनाम्नीं सह कुटुम्बानाम् उपकल्पब्रह्मर्षिगोत्रोद्भवस्य प्रकाशरावनामधेयस्य धर्मपत्नी जानकीनाम्नीं चिरञ्जीविनः अनिलनामधेयस्य दीर्घारोग्ययोग्यता सिद्ध्यर्थम् उपकल्पब्रह्मर्षिगोत्रोद्भवस्य रविकुमारनामधेयस्य धर्मपत्नी श्रीरीशानाम्नीं व्यापाराभिवृद्धिसिद्ध्यर्थं चिरञ्जीविनः श्रीजन्नामधेयस्य मातृकानां जयलक्ष्मीनाम्नीं सह कुटुम्बानाम् उपकल्पब्रह्मर्षिगोत्रोद्भवस्य शिवनागसतीशनामधेयस्य धर्मपत्नी अखिला यशस्वीनाम्नीं शीघ्रमेव उन्नत उद्योगफलसिद्धिद्वारा सत्सन्तानप्राप्तिसिद्ध्यर्थं मातृकानां विजयलक्ष्मीनाम्नीं दीर्घारोग्ययोग्यता सिद्ध्यर्थं रेचर्लगोत्रोद्भवस्य वेङ्कटवरप्रसादनामधेयस्य धर्मपत्नी राजलक्ष्मीनाम्नीं कुमारस्य मेघनानाम्नीं मुरलीकृष्णनामधेयस्य सह कुटुम्बानां कन्निङ्गलगोत्रोद्भवस्य वीरबाबुरामधेयस्य धर्मपत्नी लक्ष्मी शिवपार्वतीनाम्नीं चिरञ्जीविनः तेजस्वीनाम्नीं गौतमीकृष्णनाम्नीं सह कुटुम्बानां यजमानस्य दीर्घायुष्ययोग्यताफलसिद्धिद्वारा श्रीदुर्गामल्लेश्वरस्वामिने नमः। परिपूर्ण अनुग्रहकटाक्षफलसिद्धिद्वारा कार्तीकमासाष्टमदिवसे प्रातःकालसमये दुर्गामल्लेश्वरस्वामिने नमः। पञ्चामृताभिषेकाञ्च